सिद्धेभ्यः श्री वीतरागाय नमः। ओम नमो हरते भगवते श्रीमते पार्षतीर्थंकराय द्वादशगण परिवेष्टाय सुख ध्यानाय पवित्राय सर्वज्ञाय स्वयंभू सिद्धाय बुद्धाय परमात्मे परम सुखाय त्रिलोके मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके वसंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धनेन फंडामंडल मंडिताय विषयारिका श्रावक श्राविका प्रमुख चतु संग्रह विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय भयं छिन विंदे मृत्युम अतिकामं रतिकामं क्रोधं सर्पोपसर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमच्चक्रं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारिं सर्वगजमारिं सर्वाशमारिं सर्वगौमारिं सर्वमहिषमारिं सर्वधन्यमारिं सर्ववृक्षमारिं सर्वगुलमारिं सर्वपत्रमारिं सर्वपुष्पमारिं सर्वफलमारिं सर्वराष्ट्रमारिं सर्वदेशमारिं सर्वविस्मारिं सर्वेतासाग्निभयं सर्ववेदनीयं सर्वमोहनीयं सर्वकर्माष्टम छिंछिविंदे। ओम सुदर्शन महाराज मम चक्रम विक्रम तेजो बल शौर्य वीर्य शांतिं कुरु कुरु सर्वजनानंदनम सर्वभव्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट करवट मट्ट पत्नम द्रोणामुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुःखं हन हन दय दय पच पच कुट कुट शीघ्रं शीघ्रं यत्र सुखं त्रिलोकेषु व्याधिवर्षं वर्जितम् अभयं आरोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु। कुलगोत्र धन धान्य सदास्तु। चंद्र प्रभु वासुपूज्य मल्ली वर्धमान पुष्पदन शीतलनाथ मुनिसुव्रत नैमिनाथ पार्श्वनाथ इत्येभ्यो नमः। श्री शांतिरस्तु। अस्तु। शिवमस्तु। अस्तु। जयोस्तु। नित्यमारोग्यमस्तु। सर्वेष्टं पुष्टिरस्तु। तुष्टिरस्तु। समृद्धिरस्तु। कल्याणमस्तु। सुखमस्तु।